स्वजनं हि कथं हत्वा सुखिनः स्याम माधव स्वजनं हि कथं हत्वा सुखिनः स्याम माधव. How could we be happy after killing our own kinsman Madhava? यद्यपेते न पश्यन्ति लोभोपहत चेतसः कुलक्षय कृतं दोषं मित्रद्रोहे च पातकम् यद्यपेते न पश्यन्ति लोभोपहत चेतसः कुलक्षय कृतं दोषं मित्रद्रोहे च पातकम्. Oh Janardana, these men blinded by greed see no fault in killing one's family or being treasonable to friends incur sin. कथं न ज्ञेयमस्माभिः पापादस्मान् निवर्तितुं कुलक्षय कृतं दोषं प्रपश्यद्भिर् जनार्दन कथं ज्ञेयमस्माभिः पापादस्मान् निवर्तितुं कुलक्षय कृतं दोषं प्रपश्यद्भिर्जनार्दन. Why should we who clearly see the sin in the destruction of a dynasty not turn away from this crime? कुलक्षये प्रणश्यन्ति कुलधर्मा सनातनाः धर्मे नष्टे कुलं कृत्स्नम् अधर्मो विभवत्युत कुलक्षये प्रणश्यन्ति कुलधर्मा सनातनाः धर्मे नष्टे कुलं कृत्स्नम् अधर्मो विभवत्युत. With the destruction of the dynasty, the age-old family traditions die, and the value having been lost, vice take over the entire race. अधर्मा विभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वार्ष्णेय जायते वर्णसंकरः अधर्मा विभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वार्ष्णेय जायते वर्णसंकरः.
when non-righteous practices become common, O Krishna, the women of the family become corrupt, and with the degradation of womanhood, O descendant of Vishnu, ensures intermixture of caste. शङ्करो Shankaro, Shankaro, नरकायैव नरकायैव, नरकायैव, कुलघ्नानां कुलघ्नानां, कुलघ्नानां, कुलस्य च कुलस्य च, कुलस्य च, पतन्ति पतन्ति, पतन्ति, पितरो ह्येषाम् पितरो ह्येषां, पितरो ह्येषां, गुप्तपिण्डो लुप्तपिण्डो, लुप्तपिण्डो, दकक्रियाः दकक्रियाः, दकक्रियाः, शङ्करो नरकायैव, कुलघ्नानां कुलस्य च, पतन्ति पितरो येषां, लुप्तपिण्डोदकक्रियाः. A mixture of blood damns the destroyer of the race, and the race itself deprived of offering oblations of rice and water. The department souls of the race also fall. दोषैरेतै दोषैरेतै, दोषैरेतै, कुलघ्नानां कुलघ्नानां, कुलघ्नानां, वर्णसङ्कर वर्णसङ्कर, वर्णसङ्कर, कारकैः कारकैः, कारकैः, उत्साद्यन्ते उत्साद्यन्ते, उत्साद्यन्ते, जातिधर्माः जातिधर्माः, जातिधर्माः, कुलधर्माश्च कुलधर्माश्च, कुलधर्माश्च, शाश्वताः शाश्वताः, शाश्वताः. दोषैरेतै कुलघ्नानां वर्णसङ्करकारकैः उत्साद्यन्ते जातिधर्माः, कुलधर्माश्च शाश्वताः. The age-long caste tradition and family customs of the killers of kinsmen become extinct. उत्सन्न उत्सन्न, उत्सन्न, कुलधर्माणां कुलधर्माणां, कुलधर्माणां, मनुष्याणां मनुष्याणां, मनुष्याणां, जनार्दन जनार्दन, जनार्दन, नरके नरके, नरके, नियतं वासो नियतं वासो, नियतं वासो, भवतीत्यनु भवतीत्यनु, भवतीत्यनु, शुश्रुमा शुश्रुम, शुश्रुम, उत्सन्नकुलधर्माणां मनुष्याणां जनार्दन, नरके नियतं वासो भवतीत्यनु शुश्रुम. O Janardana, we hear that those who have lost family traditions dwell in hell for an infinite period of time. अहो बत Aho bata, aho bata, महत्पापं महत्पापं, महत्पापं, कर्तुं कर्तुं व्यव, व्यवसिता वयं सीता वयं, सीता वयं, यद्राज्य यद्राज्य, यद्राज्य, सुखलोभेन सुखलोभेन, सुखलोभेन, हन्तुं स्वजन हन्तुं स्वजन, हन्तुं स्वजन, मुद्यताः मुद्यताः, मुद्यताः. अहो ओ बत महत्पापं कर्तुं व्यवसिता वयं, यद्राज्यसुखलोभेन हन्तुं स्वजनमुद्यताः. Alas,
superior who commit gravely sinful acts of killing are kinsmen driven by the desires to enjoy royal happiness. यदि माम यदि माम प्रतीकारम् प्रतीकारम् अशस्त्रम् शस्त्रपाणयः धार्तराष्ट्रा रणेहन्युः तन्मे क्षेम तरम् भवेत् यदि माम प्रतीकारम् अशस्त्रम् शस्त्रपाणयः धार्तराष्ट्रारणे हन्युस् तन्मे क्षेमतरम् भवेत्. It would be better if the son of Dhritarashtra armed with weapons kill me in the battle while I am unarmed and unresting. संजय उवाच संजय उवाच एवमुक्त्वा जुनः संख्ये रथोपस्थ उपाविशत् विसृज्य सचरम् चापम् शोकसंविघ्न मानसः संजय उवाच एवमुक्त्वार्जुनः संख्ये रथोपस्थ उपाविशत् विसृज्य सशरम् चापम् शोकसंविघ्नमानसः. Sanjaya said, Arjuna, whose mind was agitated by grief on the battlefield, having smoked the cast aside his bow along with the arrows and sat down at the rear position of the chariot. इति श्रीमद् भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायाम् योगशास्त्रे श्रीकृष्णार्जुन संवादे अर्जुन विषाद योगो नाम प्रथमोऽध्यायः इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायाम् योगशास्त्रे श्रीकृष्णार्जुन संवादे अर्जुन विषाद योगो नाम प्रथमोऽध्यायः. In the Upanishad of Srimad Bhagavad Gita, the scripture of yoga dealing with the science of Brahman, the supreme absolute Brahma Vidya, Yoga Shastra, in the form of Sri Krishna Arjuna Samvada, dialogue between Sri Krishna and Arjuna. This is the first chapter named Arjuna Vishada Yoga, the yoga of Arjuna's dilemma.